ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशाध्यायः। ऊर्ध्वमूलं अधःशाखम् अस्वस्थं प्रागुरव्ययम् छन्दांसि यस्य पन्नानि यस्तं वेद स वेदवित्। अधश्च ऊर्ध्वं वसुधारस्य शाखा गुणा प्रबुधा विषया प्रबलाः। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अस्वस्थमेनं सविरूढमूढः मासङ्गशस्त्रेण गूढेन चित्वा तदा वदन्तः परिमार्गितव्यम् यस्मिन् गतानि वदन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये। जगद्बुद्धिप्रसुरा पुराणि निर्माणमोहासङ्गदोषः अध्यात्मनित्या विनिभूतकामः। द्वन्द्वे विमुक्ताः सद्गुणसङ्गे गच्छन्तः मूढा पदमामयन्तो। मद्भासते सज्जनसा संकल्पपावकः जन्योत्तान् निवर्तन्ते तद्धाम परमं मम। ममेवांसो जीवलोके जीवभूतः सनातनः। मनःशास्त्राणीन्द्रियाणि प्रकृतिस्थानि पश्यति। शरीरं तदप्नोति यच्चाप्युत्क्रामतीश्वरः। विद्रेतानि संजाते बाह्यगन्धानि पाशयात्। स्वं चक्षुः अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्तरमन्तं तं वापि भुञ्जनं वाप्नोति। विमूढानां पश्यन्ति ज्ञानचक्षुषः। तदन्तो च विनाशेन पश्यत्यात्मानं भासितं। तदन्तो व्याघ्रात्मानो नैनं पश्यन्ति चेतसः। राजेत्यगतं तेज जगद्भासतेऽखिलं यच्चन्द्रं तेजो विद्धिमानं। ज्ञानविश्वच भूतानि धारयाम्यहमजसा। पुष्पमेतो यदि सर्वास्मभूतसत्त्वः। अहं विशालभूता धारयाम्यहमजसा। पापानासदुष्टपदाभ्यां लोकितां सर्वासचाहं बुद्धिसान्निविष्टो मातान्तिग्रामं च। वेदैश्च सर्वैरहमेव विद्यो वेदान्तवेदविदेव चाहं। द्वाविमो पुरुषो लोके किरश्चाख्यरेव च। किरः सर्वाणि भूतानि पुरुषो किरमुच्यते। उदमहापुरुषः संज्ञा परमात्मेति उदाहरणः। जो लोकत्रयं विश्वविभक्तिमभयसुरः। यस्मात् केवलमतीतः किरदपि तस्मिन् लोके भेदः च विभवः पुरुषोत्तमः। जो मामेव सम्पूर्णः जानाति पुरुषोत्तमं स स्वभावे परितिमा स्वभावेन भारत। इति गुह्यतमशास्त्रमिदमुक्तं मया नघ। तद्बुद्धः बुद्धिमान् स कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीमद्भागवते ऊर्ध्वमूलमदशाध्यायः। धन्यवाद। धन्यवाद साई।